श्री गुरुचरणारविंदाभ्यां नमो नमः। श्रीरामचंद्रपरब्रह्मणे नमो नमः। विश्वेश्वरं शाम्बमूर्तिं प्रणिपत्य गिरिं गुरुं टीकां शिशिरितां कुर्वे तर्कसङ्ग्रहदीपिका। दीपिकायाम् अनुमानप्रकरणम् आचार्यैः विशदरूपेण सम्यक् सर्वमपि उक्तमासीत्। एतत्तु मया तु तावत् वक्तुं न शक्यते। तत्तु केवलम् अस्माकं स्मरणार्थं स्मृत्यर्थं किञ्चित् सङ्ग्रहरूपेण अंशरूपेण किञ्चित् इदानीं चिन्तनावसरम् उच्यते। अनुमितिकरणम् अनुमानम् परामर्शजन्यज्ञानम् अनुमितिः परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितिः भवति। पर्वतः धूमवान् पक्षधर्मता ज्ञानं। पर्वतः पक्षे धूमवान् इत्यत्र हेतुः वर्तते। पक्षे यः हेतुः वर्तमानत्वं पक्षधर्मता ज्ञानं भवति। धूमाधिकरण वृत्ति अत्यन्ताभाव अप्रतियोगी वणि सामानाधिकरणं व्याप्तिः। तदधिकरण वृत्ति अत्यन्ताभाव अप्रतियोगी साध्य समानाधिकरणं व्याप्तिः खलु। अत्र धूमाधिकरणं धूमः हेतुः। तत्र वृत्ति अत्यन्ताभावः। धूमाधिकरणं किं भवति? महानसं भवति, पर्वतं भवति। तत्र धूमाधिकरणे वृत्ति अत्यन्ताभावः वह्नेः लभ्यते वा चेत् न लभ्यते। तत्र उदासीन घटादिकम् अभावरूपेण स्वीक्रियते। अभावी यो अनियोगिताश्रयः खलु अभावः। तद् अनियोगितायां प्रतियोगिता वह्निष्ठप्रतियोगिता निरूपित अनियोगिता भवति। प्रतियोगितायाः अभावः तदेव वह्नेः व्यापकत्वमपि भवति। तद् वह्नेः अधिकरणं महारसं तद् समानाधिकरणं धूमे हेतुः वर्तते इति व्याप्तिः तत्र भवति। पर्वतः वह्निव्याप्य धूमवान् इति परामर्शः। पर्वतः पक्षः, वह्निः साध्यं, धूमः हेतुः। वह्निधूमयोर्मध्ये समानाधिकरण्यं। वह्निव्याप्य तत्र व्याप्तिः वर्तते। वह्निव्याप्य धूमवान् इति। अतः व्याप्तिविशिष्ट पक्षधर्मताज्ञानं परामर्शः भवति। पर्वतः वह्निमान् इति अनुमितिः। परामर्शानन्तरं पर्वतः वह्निमान् इति अनुमितिः अपि जायते। प्रत्यक्षादौ अतिव्याप्तिवारणाय परामर्शजन्यत्वे सति इति पद उपादानं। परामर्शजन्यत्वे सति ज्ञानत्वम् इत्युक्तं खलु लक्षणम्। यदि केवलं ज्ञानत्वं वदामः किं भवति? ज्ञानत्वं प्रत्यक्षे अपि भवति, उपमाने अपि भवति, सार्धबोधे अपि भवति इति कारणात् तत्र अतिव्याप्तिवारणाय परामर्शजन्यत्वे इति उक्तं। परामर्शजन्यत्वे सति ज्ञानत्वम् इत्युक्तं। तदेव परामर्शध्वंसे अतिव्याप्तिवारणाय ज्ञानत्वपद उपादानं। परामर्शः अस्ति चेत् परामर्शजन्यत्वं खलु अस्माकं लक्षणे वर्तते। परामर्शध्वंसः परामर्शे एव जन्यते। तत्रापि अतिव्याप्तिः स्यात् खलु। इत्युक्ते ज्ञानत्वपद उपादानं। ज्ञानत्वपद परामर्शध्वंसे ज्ञानत्वं नास्ति इति कारणात् तत्र अतिव्याप्तिः वारिता भवति। अत्र अक्षरव्यत्यासः अधिकं वर्तते। मया टैपिङ्ग् तावत् सम्यक् न क्रियते, क्षन्तव्यः। परामर्शजन्यत्वे सति ज्ञानत्वं पक्षता सहकृत परामर्शजन्यत्वे सति ज्ञानत्वम् इति। परामर्शजन्यप्रत्यक्षे अनवव्यवसायप्रत्यक्षे अपि अतिव्याप्तिः भवति तत्र। तदर्थमेव हेत्वविषयकत्वे सति इत्यपि वक्तव्यं भवति। हेत्वविषयकत्वे सति परामर्शजन्यत्वे सति ज्ञानत्वम् इति तत्र वारणाय उच्यते। तत्र पक्षताज्ञानं पक्षत्वं भवति। परामर्शजन्यत्वे सति ज्ञानत्वं पक्षता सहकृत परामर्शजन्यत्वे सति ज्ञानत्वम् इति वक्तव्यं भवति। परामर्शजन्यत्वं पक्षता सहकृत परामर्शजन्यत्वं तत्र अपेक्षते। पक्षताज्ञानम् इत्युक्ते पक्षत्वं। साध्यसंशयरूपं पक्षत्वम् इत्युक्ते संशयस्य तु प्रत्यक्षं प्रति कारणता नास्ति। यदि प्रत्यक्षम् अस्ति चेत् तत्र संशयस्य कारणता कदापि न भवति। विशिष्टवैशिष्ट्यावगाहि ज्ञाने
पक्षता सहकृतपरामर्शजन्यज्ञानं नास्ति। भूतलं वह्निव्याप्य धूमवत् पर्वतवत्। वह्निव्याप्य धूमवान् पर्वतः इत्यत्र तु तत्र विशेष्यः भवति, अधिकरणं भवति पर्वतः। वह्निव्याप्य धूमवत् इति भवति व्याप्तिविशिष्टः, तदा भवितुम् अर्हति। अत्र भूतलं वह्निव्याप्य तत्तु विशिष्टज्ञानं भवति। वह्निव्याप्य धूमवत् पर्वतवत् इति विशिष्टज्ञानं भवति। यदा वयं वदामः भूतलं वह्निव्याप्य धूमवत् पर्वतवत् इति वदामः, तत् विशिष्टवैशिष्ट्यावगाहि ज्ञानं भवति। तत्र पक्षता सहकृतपरामर्शजन्यज्ञानं नास्ति। तत्र पक्षता, प्रथमं पक्षतायां पर्वतः अस्ति, इदानीं भूतलम् अस्ति। तत्र पक्षता सहकृतपरामर्शजन्यज्ञानं तदा न भवति। साध्यसंशये साध्यनिश्चयः कदापि न भवति खलु। साध्यसंशये, यदि साध्यसंशयः वर्तते चेत् तत्र निश्चयः वक्तुं न शक्यते। संशय उत्तरप्रत्यक्षे तदा तत्र संशयितायाः कारणं नास्ति। यदि वयं वदामः दूरे पश्यन् स्थाणुः वा स्तम्भः वा पुरुषः वा इति, यदा तत्रापि कोटिः वर्तते खलु, कोटयः वर्तन्ते। पुरुषत्वं पुरुषाभावत्वम् इति कोटिद्वयं, तदैव स्थाणुत्वं स्थाणु अभावत्वम् इत्यपि वर्तते, तदैव स्तम्भत्वं स्तम्भत्वाभावः इत्यपि वर्तते, कोटयः वर्तते। तत्र संशय, यदा वयं वदामः संशयानन्तरं यदा वयम् अग्रे गच्छामः तत्र पश्यामः पुरुषः अयं पुरुषव्याप्य करपादादिमा इति वदामः चेत् तत्र करपाद कोटयः सन्ति, किन्तु कोट्याम् एकस्यापि व्याप्यधर्मः गृहीतः चेत् तत् विशेषदर्शनं भवति। यदि वयं पुरुषव्याप्य करपादादिवत् इति करपादादिमन् इति यदा तत्र व्याप्यधर्मः गृहीतः भवति तदेव विशेषदर्शनम् इत्युक्ते। संशयोत्तरप्रत्यक्षस्य कारणं किं? विशेषदर्शनं। संशयानन्तरं यदि प्रत्यक्षं भवति चेत् तादृशविशेषदर्शनं, करपादादिदर्शनमेव तत्र विशेषदर्शनमेव तत् प्रत्यक्षस्य, पुरुषः इति प्रत्यक्षस्य कारणमपि भवति। तत्र पक्षे साध्यवत्तावगाहि निश्चयः सिद्धिः, पर्वतः वह्निमान् इत्याकारकनिर्णयः। पक्षे साध्यवत्ता अवगाहि निश्चयः, पक्षे साध्यावगाहि निश्चयः, साध्यवत्ता अवगाहि निश्चयः एव सिद्धिः इत्युच्यते। तस्य आकारः कथं भवति? पक्षे पर्वतः वह्निमान् इत्याकारनिर्णयकः एव भवति, अनुमितिरूपः एव तत्र भवति निर्णयः। शिशाधीश इत्युक्ते साधयितुम् इच्छा, शिशाधीश इति। वयं किं साधयितुम् इच्छामः? साध्यं साधयितुम् इच्छामः। अतः शिशाधीश इत्युक्ते पर्वते वह्नि अनुमतिः मे जायताम् इत्यादि इच्छा भवति चेत् तदेव शिशाधीश इत्यपि वक्तुं शक्यते। यत्र अनुमतिः जायते, यत्र यत्र अनुमतिः जायते इति चेत् यत्र सिद्धिः वर्तते, सिद्धिः इत्युक्ते पक्षे साध्यनिश्चयः खलु सिद्धिः, सिद्धिः वर्तते। शिशाधैष, पर्वते मे वह्नि अनुमतिः जायतामिति शिशाधैष तत्र वर्तते। यदा सिद्धिः अपि अस्ति, शिशाधैष अपि अस्ति, तत्र अनुमतिः अवश्यं जायते। यदा पर्वतः वह्निमान् इति सिद्धिसत्त्वेपि पर्वतः पर्वते वह्नि अनुमतिः मे जायताम् इति इच्छया वह्निमान् इति अनुमतिः जायते। यतः तत्र सिद्धिसत्त्वेपि शिशादेशः बलवत्तरः भवति, तेन अनुमतिः जायते। यदि सिद्धिः अस्ति पर्वतः वह्निमान् इति, तदनन्तरमपि यदि पर्वते वह्निः इति अनुमतिः मे जायतामिति शिशादेशः बलात् वर्तते चेत् तत्र अनुमतिः अवश्यं जायते। तत्र शिशादेशः विरहरूपविशेषण अभावः वर्तते। तस्य शिशादेशः स्वरूपस्य विशिष्ट अभावप्रयोजकत्वात्, विशिष्ट अभावे तु तत्र अनुमतिः जायते। तदेव यदा परामर्शः अपि वर्तते, शिशाधैष तादृश साधयितुम् इच्छा अपि वर्तते, किन्तु सिद्धि अभावः वर्तते, तदापि अनुमतिः जायते, तत्रापि अनुमतिः जायते एव। अत्र प्रश्ने
अत्र अनिमितिः फलं भवति। तत्र परामर्शः शिशादेश सिद्ध्यभावः वर्तते। सिद्धिः नास्ति चेदपि शिशादेशः वर्तते, परामर्शः अपि वर्तते चेदपि अनुमतिः जायते एव। सिद्धिरूपविशेष्य अभावात्, तत्र सिद्धि अभावः खलु, तद्विशेष्यं तत्र नास्ति। उपरि तु विशेषण अभावः, शिशादेशः विरह अभावस्य विशेषण अभावः, विरहरूपविशेषण अभावः। शिशादैषा एव वर्तते, शिशादैषा विरहं नास्ति तत्र, अतः शिशादैषा विरहरूपविशेषणस्य अभावः तत्र दृष्टम्। अत्र सिद्धिरूपविशेष्य अभावः दृष्टं भवति, तत्र उच्यते सिद्धिरूपविशेष्याभावात् शिशादैषा विरहविशिष्टायाः सिद्धेः अभावशिष्यत्वेन पक्षता सहकृत परामर्शसत्वात्, तत्र पक्षता सहकृत परामर्शः वर्तते इति कारणात् अनुमतिः जायते एव। परामर्शः अस्ति चेत् अनुमतिः जायते एव खलु। परामर्शः अस्ति, सिद्ध्यभावः, सिद्धिः नास्ति, शिशादैषः विरहः, शिशादैषः अपि नास्ति, तदापि अनुमतिः जायते एव। कथम् इत्युक्ते तत्र शिशादैषः उत्तेजकः भवति, उभयाभावात्। उभयाभावः इत्युक्ते सिद्धेः अपि अभावः वर्तते, शिशादैषायाः अपि अभावः, विरहः इत्युक्ते अभावः एव, द्वयोः अभावः। अतः उभयाभावात् शिशादैषा विरहविशिष्टसिद्ध्यभावरूपपक्षतायाः, शिशादैषा विरहविशिष्टसिद्ध्यभावरूपपक्षतायाः सत्त्वेन तत्र पक्षता सहकृत परामर्शसत्वात्, पक्षताया तत्र परामर्शसत्वात् तत्र अनुमतिः जायते एव। उत्तेजकत्वम्, उत्तेजकः तत्र शिशादैषः एव उत्तेजकः भवति। कथम् इत्युक्ते उत्तेजकत्वं नाम किं? प्रतिबन्धकता अवच्छेदकीभूत अभावप्रतियोगित्वम् इति। यत्र अनुमतिः प्रतिबध्यते इत्युक्ते शिशादैषा विरहविशिष्ट असिद्धिः, शिशादैषा विरहमपि अस्ति, असिद्धिः अपि अस्ति, तत्र परामर्शः नास्ति, तदा चेत् अनुमतिप्रतिबन्धकः। तन्निष्ठप्रतिबन्धकतावच्छेदकविशेषणीभूत अभावः शिशादैषा विरहः भवति, तत्प्रतियोगिता शिशादैषां वर्तते। तदैव परामर्शः वर्तते, सिद्धिः अपि वर्तते, किन्तु शिशादैषा विरहः, शिशादैषा तत्र नास्ति चेदपि तत्र अनुमतिप्रतिबन्धकः भवितुम् अर्हत्येव। तदैव यदा उदाहरणार्थम् इदानीं पश्यामः चेत् किञ्चित् अवगन्तुं सुलभः भवति। वह्निसत्त्वेपि चन्द्रकान्तमणिसत्त्वे दाहः न भवति खलु। वह्निः अस्ति किन्तु चन्द्रकान्तमणिः अस्ति चेत् दाहः न भवति, अतः चन्द्रकान्तः दाहप्रतिबन्धकः भवति। तदेव चन्द्रकान्त सूर्यकान्त उभयसत्त्वेपि दाहः जायते, यतः तत्र चन्द्रकान्तमणेः सूर्यकान्तमणिः उत्तेजकः भवति, उत्तेजकत्वात् तत्र दाहः भवत्येव। तदेव उत्तेजकाभावविशिष्टचन्द्रकान्ताभावः दाहं प्रति कारणम्। उत्तेजक अभावविशिष्टः भवति चन्द्रकान्तमणिः, तत्र उत्तेजकत्वं नास्ति, सूर्यकान्तमणौ एव उत्तेजकत्वं वर्तते। अतः चन्द्रकान्तमणेः अभावः अस्ति चेत्, अर्थात् चन्द्रकान्तमणिः नास्ति चेत् तत् दाहं प्रति कारणं भवितुम् अर्हति। तत्र चन्द्रकान्तमणिः नास्ति, अतः दाहं तु जायते एव। उत्तेजकमपि नास्ति, सूर्यकान्तमणिः अपि नास्ति, तदेव चन्द्रकान्तमणिः अपि नास्ति, अतः दाहं तु भवत्येव। उत्तेजकाभावविशिष्टचन्द्रकान्तमणिः, उत्तेजकाभावविशिष्टचन्द्रकान्तमणिः यदि अस्ति चेत् चन्द्रकान्तमणौ उत्तेजकाभावं नास्ति। एवमपि उत्तेजकाभावविशिष्टम् उत्तेजकाभावविशिष्टं सूर्यकान्तमणिरपि नास्ति। चन्द्रकान्तमणिः नास्ति, सूर्यकान्तमणिः नास्ति, किन्तु चन्द्रकान्तमणिः अस्ति। उत्तेजकाभावः चन्द्रकान्तमणौ वर्तते। तादृशचन्द्रकान्तमणिसत्त्वे दाहस्य प्रतिबन्धकः भवति। तन्निष्ठप्रतिबन्धकता अवच्छेदकीभूतः सूर्यकान्त अभावः, तत्प्रतियोगित्वं कुत्र वर्तते?
अभावस्य प्रतियोगित्वं सूर्यकान्तमेव वर्तते। अतः सूर्यकान्तः उत्तेजकः इत्युक्तम्। एवं अंशाः किञ्चित् अस्माभिः स्मर्तव्याः भवति, तदा सुलभं भवति। आचार्यस्य विशदरूपेण यदुक्तं तत् पठनसमये केवलं स्मृतौ एते अंशाः यदि वर्तन्ते चेत् सुलभतया अवगन्तुं शक्यते इति मम आशयः। धन्यवादाः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग्।